यस्य ज्ञानदया सिन्धो रगाधस्यानुनघा गुणाः सेव्यतामक्षयो धीराः शश्रिये चामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम्। अथ वाक्वर्गः। ब्राह्मी तु कल्याणी भवती वदतु। ब्राह्मी तु भारती भाषा ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती व्याहार उक्तिर्लपितं भाषितं वचनं वचः अपभ्रंशोपशब्दस्यात् शास्त्रे शब्दस्तु वाचकः तिङ्सुबन्तचयो वाक्यं क्रिया वाकारकान्विता श्रुतिस्त्रीवेद आम्नायस्त्रयी धर्मस्तु तद्विधिः स्त्रियां ऋक्सामयजुषी इति वेदास्त्रयस्त्रयी शिक्षेत्यादिश्रुतेरङ्गम् ओङ्कारप्रणवौ समौ इतिहासः प्रणीतम् उदात्ताद्यास्त्रयस्वराः आन्वीक्षिकी दण्डनीति तर्कविद्यार्थशास्त्रयोः आख्यायिकोपलब्धार्था पुराणं पञ्चलक्षणं प्रबन्धकल्पना कथा प्रवह्लिका प्रहेलिका स्मृतिस्तु धर्मसंहिता समासङ्ग्रहः समासार्था किंवदन्ती जनश्रुतिः वार्ता प्रवृत्तिर्वृत्तान्त उदन्तस्यादथाह्वयः आख्याह्वे अभिधानं च नामधेयं च नाम च हूतिराकारणाह्वानम् संहूतिर्बहुभिः कृता संहूतिर्बहुभिः कृता विवादो व्यवहारस्यात् विवादो व्यवहारस्यात् उपन्यासस्तु वाङ्मुखम् उपोद्घात उदाहारः शपनं शपथः पुमान् प्रश्नोऽनुयोगः पृच्छा च प्रतिवाक्योत्तरे समे मिथ्याभियोगोऽभ्याख्यानम् मिथ्याभियोगोऽभ्याख्यानम् अथ मिथ्याभिशंसनम् अथ मिथ्याभिशंसनम् अभिशापः प्रणादस्तु शब्दस्याद् अनुरागजः यशः कीर्तिः समज्ञा च यशः कीर्तिसमज्ञा च
यशः विसर्गस्य सकार सकारादेशः यशः कीर्तिः समज्ञा च यशः कीर्तिः समज्ञा च तव स्तोत्रं स्तुतिर्नुतिः स्तव स्तोत्रं स्तुतिर्नुतिः स्तव स्तोत्रं स्तुतिर्नुतिः आम्रेडितं द्विस्त्रिरुक्तम् आम्रेडितं द्विस्त्रिरुक्तम् आम्रेडितं द्विस्त्रिरुक्तम् उच्चैर्घुष्टं तु घोषणा उच्चैर्घुष्टं तु घोषणा उच्चैर्घुष्टं तु घोषणा काकुस्त्रियां विकारो यः काकुस्त्रियां विकारो यः काकुस्त्रियां विकारो यः शोकभीत्यादिभिर्ध्वनेः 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 अवर्णाक्षेपनिर्वाद अव अवर्णाक्षेपनिर्वाद अवर्णाक्षेपनिर्वाद परिवादापवादवत् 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 उपक्रोशो जुगुप्सा च उपक्रोशो जुगुप्सा च उपक्रोशो जुगुप्सा च कुत्सा निन्दा च गर्हणे कुत्सा निन्दा च गर्हणे कुत्सा निन्दा च गर्हणे पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् भर्त्सनं त्वपकारघीः भर्त्सनं त्वपकारगीः भर्त्सनं त्वपकारगीः यस्य निन्द उपालम्भः यस्य निन्द उपालम्भः यस्य निन्द उपालम्भः तत्र स्यात् परिभाषणम् तत्र स्यात् परिभाषणम् तत्र स्यात् परिभाषणम् तत्र त्वाक्षारणाय स्यात् तत्र त्वाक्षारणाय स्यात् तत्र त्वाक्षारणाय स्यात् आक्रोशो मैथुनं प्रति आक्रोशो मैथुनं प्रति आक्रोशो मैथुनं प्रति स्यादाभाषणमालापः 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 प्रलापोऽनर्थकं वचः प्रलापोऽनर्थकं वचः प्रलापोऽनर्थकं वचः अनुलापो मुहुर्भाषा अनुलापो मुहुर्भाषा अनुलापो मुहुर्भाषा विलापः परिदेवनम् विलापः परिदेवनं विलापः परिदेवनं विप्रलापो विरोधोक्तिः विप्रलापो विरोधोक्तिः विप्रलापो विरोधोक्तिः सल्लापो भाषणं मिथः सल्लापो भाषणं मिथः सल्लापो भाषणं मिथः सुप्रलापः सुवचनम् सुप्रलापः सुवचनं सुप्रलापः सुवचनम् अपलापस्तु निह्नवः अपलापस्तु निह्नवः अपलापस्तु निह्नवः Till here we will
study. This is around 20 lines, I think. So, Dhanyavadaha. Sorry, I will. You can mute yourself. I will just. Idanim kaha vaktumichati. Chanting. Meenakshi Vaikalatur. Right from Kubera. Kubera Strambaka Sakaha Sulunga. Yeah. You need the screen, madam. Yeah. I need the screen. One nimisham. Ek nimisham. Kubera Strambaka Sakaha. Please start. कुबेरस्त्रयम्बको सखो यक्षराङ्गुह्यकेश्वरः मनुष्यधर्मा धनदो राजराजोदनाधिपः किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः पिङ्गैलविलश्रीदः पुण्यजनेश्वराः अस्योद्यानं च चैत्ररतं पुत्रस्तु नलकूबरः कैलासस्थानमलका पूर्विमानं तु पुष्पकं चात्किन्नरः किं पुरुषः तुरङ्गवदनो मयुः निर्धनास्वेवधिर्वेदा அது வந்து निधिर्नाशेवधिर्भेदाः पद्मशङ्खादयो निधेः पद्मश्च शङ्को मकरकच्छपौ मुकुन्दकुन्दनीलाश्च खर्वश्च निधयो नव व्योमवर्गः द्यौदिवौ द्वे स्त्रियामभ्रं व्योमपुष्करमम्बरं नभोऽन्तरीक्षं गगनम् अनन्तं सुरवर्त्मखं वियद्विष्णुपदं वातु पुंस्याकाशविहायसी विहायसोऽपि न कोऽपि धुरपि स्यात् तदव्ययम् तारापतः शब्दगुणो मेघद्वारं महाबिलं विहाय शकुने पुंसी गगने पुन्नपुंसकम् अत दिग्वर्गः. धन्यवादः. Next time Digvarga you can tell. Very good. Okay, thank you. धन्यवादः. इदानीं भरतराव आगच्छामि. इदानीं रामकृष्णन् श्रीनिवासन्. राम महोदय. எங்கேன்னு சொல்றேன் சார். अग्निर्वैश्वानरो अग्निर्वैश्वानरो वह्निः वीतिहोत्रो धनञ्जयः कृपीडयो निर्ज्वलनो जातवेदास्तनूनपात् बर्हिः कृष्णवर्त्मा शोचिस्केश उपर्बुधः आश्रयासो बृहद्भानुः कुशानुपावनो नलः रोहिदार्श्वो वायुसखः शिकावाना सुषुक्षणिः हिरण्यरेताहुदबुक् दहनो हव्यवाहनः सप्ताचि दमुना शुक्रः चित्रभानुर्विभावसुः सुचिरपित्तम् और्वस्तु बाणवो बडवानलः वह्ने द्वयो ज्वालकीला वचिर्हेदिशिखास्त्रियाम् त्रिषु स्फुल्लिङ्गनिकणः सन्तापः सज्वरः समौ
उल्कासान् निर्गतज्वाला भूतिर्भसितभस्मनि धर्मराज पितृपतिः समवर्ती परेतराड कृतान्तो यमुना भ्राता समनो यमराड यमः कालो दण्डधर श्रद्धः देवो वैवस्वतोऽन्तकः That Shraddha Deva is one. Shraddha Deva is one word. Kalo Dandadaraha Shraddha Devaha देवो वैवस्वतोऽन्तकः राक्षसकौणपक्रव्यादोस्त्रभाषरः रात्रिचरः कर्बुरो निकषात्मजः यातु दानपुण्यजनो नैऋतो यातु रक्षसी प्रचेता वरुणपासी पादसाम् अदिरपदिः श्वसन स्पर्शनो वायुः श्वसनः वायु अपर सोल्ना सर वायु अपर सोल्लम्मा धन्यवादः महोदय धन्यवाद राम राम वैभवी बोंगले हिरण्यरेता हुतवु हिरण्यरेता हुतवुक् दहनो हव्यवाहनः सप्ताचिर्दमुना शुक्रचित्रबाणुर्विभावसुः शुचिरपित्तमौर्वस्तु वाडवो वडवानलः वन्यद्वयो ज्वालकीलौ अर्चिर्हेतिशिखास्त्रियां त्रिषु स्फुल्लिङ्गोऽग्निकणः सन्तापः सञ्ज्वरौ समौ पुल्लिंगो कड़े स्फुलिंगो त्रिषु स्फुलिङ्गोऽग्निकणः सन्तापः सञ्ज्वरौ समौ उल्का स्यात् निर्गतज्वाला भूतिर्भसितभस्मनि क्षारो रक्षा च दावस्तु दावो वनहुताशनः दवो वनहुताशनः धर्मराजः पितृपतिः समवर्ती परेतराट् कृतान्तो यमुनाभ्यार्था शमनो यमराढ्यमः कालो दण्डधरश्राद्ध देवो वैवस्वतोऽन्तकः राक्षसः कौणपक्रम्यात् क्रव्यादो आशरः रात्रिञ्चरो रात्रिचरः कर्वरो निकषात्मजः कर्वरो निकषात्मजः यातु दानः पुण्यजनो नैऋतो यातु रक्षसी प्रचेता वरुणः पाशी यात साम्पतिरपतिः श्वसनस्पर्शनो वायुर् धन्यवाद वैष्णवी which standard you are studying? Sixth standard. Which school? Vidyakshetra. Okay, very nicely you are telling, but only thing is you have to focus on the Hraswa Dirgha. See, for example, Yatu Rakshasi. Okay, in some places it will be Rakshasi, all those things. You have to focus on the exact pronunciations and the exact Yatu Rakshasi, Karburo. Okay. So actually your voice is very good, your accent, everything is very good. So if you just focus on slight Hraswa Dirgha, you will be able to master this faster. Okay, Mahodaya. Dhanyavadaha. Very nicely told. Dhanyavada. Is your name Vaibhavi or your mother's name Vaibhavi? My name is Vaibhavi. Okay, Dhanyavada. Okay. Dhanyavada. Vaibhavi has recited very nicely. Next we will go to Ekanvisham. Rupa Sudha. Namaste, Mahodaya. Yama Yamava. Ellaru in the Yamanamani. Dharmaraja 136. Solunga. Sir. Dharmaraja Pitrupati Samavarti Parerat Nisanto Yamuna Bhrata Yamano Yamaradyamaha Kalo Dandadharasha
देवैव स्वतोऽन्तकः राक्षसः कोणव्यादो स्रपाशरः रात्रिञ्चरो रात्रिचरः कर्बुरो निकषात्मजः यातु धान पुण्यधनो यातु धान पुण्यजनो नैऋतो यातु रक्षसि प्रचेतावर्णपाशी यादम्पतिरपतिः श्वसनस्पर्शनो वायुर्मातृश्वासदा गतिः वृषदश्वो गन्धवहो गन्धवाहानिलाशुगाः समीरमरुत्जगत्प्राणप्रभन् समीरणाः नभस्वद्वात पवन पवमान प्रभञ्जनाः प्रकम्पनो महावातो भञ्जावातश्ववृष्टिकः प्राणोपान समानश्चोदान उदानव्यानौ च वायवः दीव्यानगुदेपान समानो अभिमण्डले उदानखण्डदेशे स्यात् क्षम व्यानो सर्वशरीरगः ஹலோ अवलदाना ओके அது வரைக்கும் சொல்லிருக்கேன் சார் ஆமா नन्न भवती सम्यक् उक्तवती अद्य बहु अतीव सम्यक् उक्तवती थैंक यू सर धन्यवादः धन्यवादः विशालाक्षी राम राम सर स्वर्गवर्ग ಎಂದು ಸ್ವಲ್ಪ ಮೊದಲನೇದೇವಾ ಮೊದಲನೇ ಸರ್ स्वरव्ययं स्वर्गनाक त्रिदिव त्रिदशालयाः सुरलोकोद्योदिवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम् अमरा निर्जरा देव त्रिदशा विबुधा सुराः सुपर्वाणः सुमनसस्त्रिदिवेशादिवौकसः आदितेयो दिविशदो लेखा अदितिनन्दनाः आदित्या ऋभवो स्वप्ना अमर्त्या अमृतान्धसः बहिर्मुखा कृतभुजो गीर्वाणादानवारयः वृन्दारका दैवतानि पुंसि वा देवता स्त्रियाम् आदित्या विश्ववसवस्तुषिता तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवताः विद्याधराप्सरो यक्षरक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकसिद्धो भूतोऽमि देवयोनयः असुरा दैत्यदैत्येय धनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुता पूर्वदेवासुरद्विषः सर्वज्ञ सुगतो बुद्धो धर्मराजस्तथा तथागतः समन्त्र भद्रो भगवान् मारजिल्लोकजिज्जिनः षडभिज्ञो दशबलो अद्वैवादिविनायकः मुनीन्द्र श्रीघनशास्ता शाक्यमुनिस्तुयः सशाक्यसिंह सर्वार्थ सिद्धशोद्धोदनिश्चसः तत्र किं कर्तव्यम् इत्युक्ते एकनिमिषं सशाक्यसिंहः सर्वार्थसिद्धः इति एकं पदं तर्हि सशाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्चसः एवं वक्तव्यम् सशाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्चसः गौतमश्चार्कबन्धुश्च मायादेवी सुतश्च सः ब्रह्मात्मभुः सुरज्येष्ठ परमेष्ठी पितामहः हिरण्यगर्भो लोकेश स्वयंभूश्चतुराननः धाताब्जयो निर्द्रुहिणो विरिञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृड्विधिः नाभिजन्माण्डजः पूर्वो निधनः कमलोद्भवः सदानन्दो रजो मूर्तिर्सत्यको हंसवाहनः विष्णुर्नारायण कृष्णो वैकुण्ठो विष्टरश्रवाः दामोदरो हृषीकेश केशवो माधवः स्वभूः
दैत्यारिः पुण्डरीकाक्षो गोविन्दो गरुडध्वजः पीताम्बरोज्युतशार्ङ्गी विश्वक्सेनो जनार्दनः उपेन्द्र इन्द्रवरजश्चक्रपाणिश्चतुर्भुजः पद्मनाभो मधुरिपुर्वासुदेवस्त्रिविक्रमः देवकीनन्दनः शौरी श्रीपतिः पुरुषोत्तमः वनमाली बलिध्वंसी कंसारातिरद्धोक्षजः विश्वम्भरः कैटभजिद्विदुः श्रीवत्सलाञ्छनः पुराणपुरुषो यज्ञपुरुषो नरकान्तकः जलशायी विश्वरूपो मुकुन्दो मुरमर्दनः वसुदेवोऽस्य जनकः स सयेव आनकदुन्दुभिः एवानकदुन्दुभिः बलभद्र from here प्रलम्भग्नो next class बलदेवोच्युताग्रजः बलभद्र next time धन्यवादः अतीव उत्तमरीत्या उक्तवती धन्यवादाः इदानीं भरतराव महोदय from Dharmaraja Pitrupati, I will recite. Dharmarajah Pitrupati Samavarti Paretarat Krutanto Yamuna Bhrata Shamano Yamaradyamaha Kalo Dandadhara Shraddha Devo Vaivaswatontakaha Rakshasah Kaunapah Kravyadosrapa Asharaha Ratrincharo Ratricharah Karburo Nikashatmajaha Yatu Dhanah Punyajano Nairuto Yatu Rakshasi प्रचेता वरुणः पाशी यादसाम्पतिरप्पतिः श्वसनस्पर्शनो वायुर्मातरिश्वासदा गतिः पृषदश्वो गन्धवहो गन्धवाहा नीलाशुगाः समीरमारुतमरुज्जगत्प्राणसमीरणाः नभस्वद्वातपवनः पवमानप्रभञ्जनाः प्रकम्पनो महावातो झञ्झावातः सवृष्टिकः प्राणोपानः समानश्चोदानव्यानौ च वायवः हृदि प्राणो गुदेपानः समानो नाभिमण्डले उदानः कण्ठदेशे स्याद्व्यानः सर्वशरीरगः शरीरस्था इमे रंहस्तरसीतुरयस्यदः जवोऽथ शीघ्रं त्वरितं लघुक्षिप्रमरन्दृतं सत्वरञ्च फलं तूर्णमविलम्बितमाशु च सततानारताश्रान्तसन्तता विरता निशं नित्यानवरता जस्रमप्यथातिशयो भरः अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरम् अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरम् अतिमात्रा सो अतिवेलभृशात्यर्थ अतिमात्रोद्गाढनिर्भरम् तत्र सवर्णदीर्घसन्धिः अस्तु महोदय अतिवेलभृशात्यर्थात् तात् नास्ति अतिवेलभृशात्यर्थातिमात्रोद्गाढनिर्भरम् अतिवेलभृशात्यर्था तीव्रैकान्तनितान्तानि गाढबाढदृढानि च क्लीबे शीघ्राद्य सत्त्वे स्यात् त्रिष्वेषां सत्त्वगामी यत् कुबेरस्त्र्यम्बकसखो यक्षराड्गुह्यकेश्वरः मनुष्यधर्माधनदो राजराजो धनाधिपः किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः यक्षैकपिङ्गलैविलश्रीदपुण्यजनेश्वराः अस्योद्यानं चैत्ररथं पुत्रस्तु नलकूबरः कैलासस्थानमलका पूर्विमानन्तु पुष्पकं स्यात् किन्नरः किं पुरुषस्तुरङ्गवदनो मयुः निधिर्नाशेवधिर्भेदाः पद्मशङ्खादयो निधेः महापद्मश्च पद्मश्च शङ्खो मकरकच्छपौ
मुकुन्दकुन्दनीलाश्च खर्वश्च निधयो नव इति स्वर्गवर्गः। धन्यवादः। अतीव उत्तमरीत्या उक्तवान् भरत महोदय, सम्यक् उक्तवान्। धन्यवादः। चित्रा भगिनी। नमस्ते सर। लाइन नंबर 123. हा हा हू चैव माद्या. அதெல்லாம் ஆயிடுச்சு. நீங்க ஸ்வர்க வர்க்காவே முடிச்சிட்டு போட்டிருக்கேன். இல்ல நான் முடிக்கல சார், இன்னும் அங்க கொஞ்சம் கொஞ்சம் பண்ணிட்டு இருக்கேன். ஓகே ஓகே, சரி சரி. हा हा हू चैव माद्या गन्धर्वा त्रिदिवौकसाम् अग्निर्वैश्वानरो वह्निर्वीतिहोत्रो धनञ्जयः त्रिपीटयो निर्ज्वलनो जातवेदास्तु तनो नपात् भर्हिः सुष्मा कृष्णवत्मा सोशिष्केश उषर्बुधः आश्रयाशो बृहद्भानुः कृशानुः पावको नलः रोहिताश्वो वायुसकशिखावाम् आसुसु सुक्षणिः हिरण्यरेता हुतबुग्दहनो हव्यवाहनः सप्ताच्छिर्धमुनाः शुक्रचित्रभानुर्विभावसुः चित्ररप्पित्तमौर्वस्तु वडवो वाड शुचिरप्पित्तमौर्वस्तु वडवो वाडवानलः वह्नेर्द्वयोज्ज्वलकिला वर्चिर्हेतिश्चिका स्त्रियां त्रिषु स्फुल्लिङ्गो सप्ता सन्तापसञ्ज्वरसमौ उल्कास्या निर्गतज्वाला भूतिर्बतितभस्मनीं क्षारो रक्षा च तावस्तु दवो वनहुताशनः धर्मराजपितृपतिः समवर्ति परेतराट् कृतान्तो यमुना भ्राता शमनो यमराट् यमः कालो दण्डधर श्रद्धदेवो कालो दण्डधर श्राद्धदेवो वैवस्वतोऽन्तकः राक्षसः कौपणक्रव्यात् क्रव्यदोत्स्रप आशरः रात्रिञ्जरो रात्रिचरः कर्बुरो निशकात्मजः निशकात्मजः कर्बुरो निकषात्मजः रात्रिञ्जरो रात्रिचरः कर्बुरो निकषात्मजः यातु धान पुण्यजनो नैऋतो यातु रक्षसी प्रचेता वरुणपासी यासां पतिरप्पित् यादासां पतिरप्पतिः. After that sir. Okay. இது ரொம்ப தட வருது, கொஞ்சம் நல்லா பிராக்டீஸ் பண்ணிக்கணும் இன்னும். அவசியம் பிராக்டீஸ் பண்ணணும். நான் சொல்றேன். So I want to share one secret before we go to another person. Just for all the elders who are trying to by heart and who are feeling it very difficult. First thing is you remove from the mind that you have a target. Next thing what I suggest is you just tell 2 lines. If you have more time, 4 lines. Don't by heart more than 4 lines per day. Per day you can do 2 lines. Even if you do 2 lines per day, you would have done 500 lines, or close to 600 lines in a year. Even if you leave out 60 days where you don't do, 300 days you leave out 60 days, 600 lines in a year you will do. So easily in 3 years you will by heart. To some extent you will by heart at least half of the Amarakosha. So it is reachable, it is within your reachable target if you just have to concentrate on 2 lines per day. For all the elders who are having responsibilities, who have to take care of elders, who have to take care of children, grandchildren. So when you retire, and if you think, when you are thinking that you will learn all Amarakosha, you will read Mahabharata, you will read Ramayana, Bhagavata, then our children will give you lot of duties. So like that there will be lot of samsara related works for everybody, whichever age you are there, whichever stage you are there in your life. So my suggestion to all the elders and professionals who are working and other things is, minimum if you can do 4 lines in a day,
it is very good. It is probably the best. It is like doing one shloka of Saundar Lahari or one shloka of Shivananda Lahari. It is like that. So that is what we are talking about, 4 lines. You are doing one shloka. Do one shloka per day, which is what I'm talking, 4 lines. If not, you do 2 lines, that is enough. That is also an Anushtup Chandas, one Ramayana shloka per day. So you focus on 2 lines per day and start by hearting. You see the output. In 10 days, you would have by hearted 20 lines. You would feel happy about yourself. Then you next 20 days you by heart. And the most important thing is to revision. By hearting is the first step only. Revision is the most important thing. If you don't revise, it is as good as you losing everything. All the efforts you put in memorizing will go for a toss if you don't revise. So the revision is the most important thing. Why are you thinking that I am spending a lot of time in making all of you recite? Because it becomes a revision for others. See, one thing is we may not have time for revision. Now, if somebody else is telling Agnir Vaishwar Rovanihi, so many times I'm hearing. So for me, it is revision. For everybody, those who have told this, it is a revision. This revision is the most important thing in any memorization. When you revise, it goes into long-term memory. Otherwise, it is always short-term memory. Short-term memory, you write in the exam, you will remember only till the exam is over. After 1 week, you ask, everything is vanished. Everything evaporates. So that is not the memory we are trying to achieve in Ashtadhyayi and Amarakosha. We are trying to achieve the long-term memory. We are trying to put these sutras, these phrases in our brain in such a way, irrespective of the age, in such a way that it stays in our long-term memory. We put that and then we try to recollect it when we are reading the actual granthas. So 2 lines per day is what I suggest. And also the other thing, I think I've already told this, you start writing these lines in a notebook. Start writing this in a notebook, and then you will see the difference. When you write, there is a connection that is made between the word, the akshara, hrasva, dirgha, alpa prana, mahaprana, and the brain, and it, because you slowly write it. When you tell ratrin charo ratrichara karburo nikashat pajaha yadu dano punyajano nerito rato rakshasi. So this kind of this one is good for people who have practiced. Now, if you have not practiced and you are doing it for the first time, your practice is ongoing, then it is better to write. If you are not getting it, even after reading it 10 times, or if you are not getting it, it is better to write 2 lines per day in the same notebook. So you have your Amarakosha diary or Amarakosha notebook. Start writing and share your writing page in an email. I will definitely put this into the website and see if it can be shared to everybody. Make sure that your handwriting is neat. So this is something which I suggest for all the elders. So for the youngsters also, don't think that you are by hearting and it is coming. The faster it comes to you, the faster it will go out. So you have to revise. Unless you don't revise, everything will go out, evaporate. So Ashtadhyayi and Amarakosha is like petrol. Petrol, if you put it on a surface, what will happen? If you put it in a tank, it will not evaporate, it is closed tank. But if you put it on a surface, petrol, turpentine, liquid and all, it will evaporate in very quickly. Like that, it will evaporate. All that you have studied will evaporate. So please remember this, all the hard work that you are putting should not go for a waste. Varun. Namaskaraha Mahodaya. Last class I left at Sanat Kumaro Vaidhatraha. Start. Sanat Kumaro Vaidhatra Svarvaidhyavashvini Sutau Nasatyavashvino Dasrabashvine Yauchatavubhau Striyam Bahushvapsarasasvarveshya Urvashi Mukhaha Ghritachi Menakarambha Urvashi Chatilottama Sukeshi Manju Ghoshadya Kathyante Psaraso Budhaihi Ahaha huhushaivamadhya gandharvastridivaukasan Agdirvaishvanaro vanhirviti hotro dhananjayah Kripitayo nirvarano jata vedastanoonapat Barhishushva krishnavartma shochishkesha usharbudhah
आश्रयाशो बृहद्भानुः कृशानुः आवको नलः रोहिताश्रो वायुसखा शिखा वानाशुशुक्षणिः हिरण्यरेताहुतभुग्दहनो हव्यवाहनः सप्तार्चिर्दमुनाः शुक्रश्चित्रभानुर्विभावसुः शुचिरपित्तमौर्वस्तु बाणवो बणवानलः वह्नेर्द्वयोर्ज्वालकीला वर्चिर्हेतिः शिखा स्त्रियां त्रिषु स्फुलिङ्गोऽग्निगणः सन्तापः सञ्ज्वरः स्वमौ उल्कास्यान्निर्गतज्ज्वाला भूतिर्भसितभस्मनि क्षारो रक्षा च दावस्तु दवो वनहुताशनः धर्मराजः पितृपतिः समवर्ती परेतराट् कृतान्तो यमुना भ्राता शमनो यमराड्यमः कालो दण्डधर श्राद्धदेवो वैवस्वतोऽन्तकः राक्षसः कोणपः क्रव्यात् क्रव्यादोऽस्रप आशरः रात्रिञ्चरो रात्रिचरः कर्बुरो निकषात्मजः यातु धानः पुण्यजनो नैऋतो यातु रक्षसी प्रचेता वरुणः पाशी यादसाम्पतिरप्पतिः श्वसनस्पर्शनो वायुर्मा Dhanyawada. From Vayu you can tell next time and close it. Okay. धन्यवादः महोदय. Venu. हरि ओम महोदय. कपर्दस्य जटाजुटा from Sargavarga. Shiva is here. Okay. Start, sir. कपर्दस्यो जटाजूटः पिनाको जगवन्दनुः प्रमदास्युपारिषदा ब्रह्मीत्याद्यास्तु मातरः ब्रह्मी महेश्वरी चैव कौमारी वैष्णवी तथा वराही च ततेन्द्राणि चामुण्डा सप्तमातरः विभूतिर्भूतिरैश्वर्य मणिमादिकमष्टदा अनिमा महिमा चैव गरिमा लघिमा तथा प्राप्ति प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धया उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी शर्वाणी सर्वमंगला अपर्णा पार्वती दुर्गा मृडानी चंडिकांबिका आर्या दाक्षायणी चैव गिरिजा मेनकात्मजा कर्ममोटी तु चामुंडा चर्ममुंडा तु चर्चिका विनायको विघ्नराज द्वैमातुर्गणाधिपा अप्येकदंत हेरंब लंबोदर गजाननाः कार्तिकेयो महासेनः शर्म जन्माषडाननः पार्वती नंदन स्कंद सेनानीरग्निभूर्गुहः बाहुलेयस्तारक तारकजित् विशाखा विशिखिवाहन शान्मातुर शक्तिधर कुमारा क्रौंचधारणः शृंगी भृंगी ऋतिस्तुंडी नंदिको नंदिकेश्वरः इंद्रो मरुत्वान् मघवान् बिडौज पाकशासनः. Mahodaya, from Indra you can tell next time. Okay. धन्यवाद. We stop the class here. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु. लोकाः समस्ताः सुखिनो भवन्तु. Ram Ram Ram. I request others also to be active and participate in the recitation. धन्यवाद.